ॐ नमो भगवते श्रीरमणाय। ॐ श्रीगणपतिमुनिने नमः। ॐ श्री उमायै नमः। उमासहस्रं षष्ठशतकम् एकविंशस्तवकम् अर्धनारीश्वरः अनुष्टुप्वृत्तम्। इतः पीत्वा कुचं स्कन्धे प्रसारितकरे ततः जयति स्मितमुद्भूतं शिवयोरेकदेहयोः। एकतो मणिमञ्जीरक्वानाहूतसितच्छदम् अन्यतो नूपुराहेन्द्रः फूत्कारः कुत तद्भयम्। गीर्वाणपृतनापालं बालं लालयदेकतः उत्सङ्गे गणसम्राज अर्भकं बिभ्रदन्यतः। विडम्बितब्रह्मचारी कोकैकस्तनमेकतः कवाटार्धनिभं बिभ्रद्वक्षः केवलमन्यतः। सेनान्यस्वादितस्तन्यम् अनुफूत्कुर्वतैकतः फूत्कारमुखरं नागमुग्रं जाग्रतमन्यतः। एकतो दूलतां बिभ्रं मृणालप्रीविडम्बिनी चक्रशुण्डालशुण्डाभं चण्डं दोर्दण्डमन्यतः। कुत्राप्यविद्यमानेऽपि वन्दनीये तदा तदा परस्परः करस्पश्च लोभतो विहिताञ्जलि। शक्रनीलः सवर्णत्वाद्भागयोरुभयोरपि ऊर्ध्वाधराङ्गसापेक्षा सन्धिज्ञानगलस्थलम्। एकतः कैरवश्रेणी निद्रामोचनलोचनम् अन्यतः कमलावासक्षणाधायकवीक्षणम्। एकतश्चक्षुषा चारुधारेणाधीतविक्रमम् अन्यतः पाणिपाथोजे खेलतो मृगबालतः। एकतो भालफलके काश्मीरेण विशेषितम् अन्यतोऽर्थीक्षणेनैव रतिभ्रूविभ्रमद्रुहा। एकतः शीतलालोकं साधुलोकशिवङ्करम् अन्यतः प्रज्वलत्प्रेक्षं दुष्टगोष्ठीभयङ्करम्। एकतो मणिताटङ्कप्रभाधौतकपोलकम् अन्यतः कुण्डलीभूतकुण्डलीभूतकुण्डले। एकतः कुस्तलान् बिभ्रदिन्द्रनीलोपमद्युतीन् अन्यतः पावकज्वाला पाटलांशुछटाजटाः। एकतः केशपाशेन कीर्णेनोरसि भासुरम् अन्यतो लम्बमानन्यभोगिनो हरताश्रियम्। अवतंसितमम्लानः पारिजातस्रजैकतः विमलो लोलमालिन्या विबुधापगयान्यतः। रौप्याचलकृतावासं प्राप्यं युक्तेन चेतसा वस्तुरामापुरामाकारं हृदि सन्निदधातु मे। कान्तार्थविग्रहे मातज्जटार्थाश्चिकुरास्तव दधत्यदप्रभस्थान्भ्रयुक्तकालाभ्रविभ्रमम्। दम्पत्योर्युवयोरेषा लोको यन्नास्ति शैलजे वामं पार्श्वं विभूषेतुं दातुं ते दक्षिणः करः। लोके स्त्रीस्तनयुग्मेन पुष्टात्येकं सुतं न वा स्तनेनैकेन शर्वाणि पुष्णासि त्वं जगत्त्रयम्। बिभ्यन्ति ह्योषितः कुक्षो वहन्त्योर्भकमेककम् अर्धकुक्षो दधासि त्वं त्रिलोकीमम्बलीलया। अनुरूपा शिवस्य त्वमनुरूपः शिवस्तव अलङ्कारोऽनुरूपो वामकलज्जोर्भकशशि। तवैव तव देहांशो हरस्यैव हरस्याः प्राणास्तु जगतां धात्री हरस्य त्वं हरस्तव। अविभक्तं भवानि स्वं भवस्य तव चोभयोः। सकृत्सत्करुणं चेतः सङ्कल्पयतु नः शिवम्। भवस्य भागमुत्सृज्य भवानी भागमात्मनः भजत्वनुष्टुभामासां सृष्टानां नारसिंहिना। एकविंशः सर्गः समाप्तः।